इति श्री आदित्यहृदयस्तोत्रं प्रारम्भः। ध्यानम्। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने। ततो युद्धः परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम्। दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्याब्रवीद्राम अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरेन्मत्वा समरे विजयष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षय्यं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन मायुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्त्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मको ह्येषा तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्धः प्रजापतिः महेन्द्रो धनधा कालो यमः सोमो ह्यम्पापतिः। पितरो वसवः साध्यो ह्यश्विनो मरुतो मनुः वायुर्वह्निः प्रजाः प्राण ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानु हरिर्यज्ञरेता दिवाकरः। हरिदस्वः-सहस्रार्ची सप्तपस्थिर्मराचिमान् तिमिरोन्मधरः शम्भो श्वस्था मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिर स्तपनो भास्करो रविः अग्निगर्भोदिते पुत्र शङ्खः शिशिरनाशनः। व्योमनाथस्तमे भेदी ऋग्यजुस्सामपारागः घनवृष्टिरपां मित्रो विन्ध्यवीधिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गळः सर्वतापनः कविर्विश्वो महातेज रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमाय द्रये नमः ज्योतिर्गणानां पतये अधिनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारांगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वर्णये विश्वकर्मणे
नमस्तमोभिविघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः एवमापत्सु कुकृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसिधीत राघवः पूजयस्तैनकामेऽग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणं जपत्वा युद्धेषु विजयष्यसि अस्मिन् क्षणेन महाबाहो रावणत्वं वदिष्यसि एवमुक्त्वा तथागस्त्यो जगाम च जगदागतम् एतच्छ्रुत्वा महातेज नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवप्रयवात्मान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृत्स्वात्मा युद्धाय समुपागतम् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अध रविरवधन्निरीक्ष्य रामम् मुदितमनाः परमां प्रहृष्यमाणाः निशिचरपति संक्षयं विद्वित्वा सुरगणमध्यगतो वचस्त्वरेति इत्यार्षे श्रीमद् रामायणे युद्धकाण्डे आदित्यहृदयस्तोत्रं सम्पूर्णम्। ॐ सूर्याय नमः। ॐ भास्कराय नमः। ॐ सूर्याय नमः।